दृष्टाकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने मुंद नारायणि नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टिष्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोस्तुते मेधे सरस्वतीवरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवी नमोस्तु ते एतते वदनं सौम्यम् लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरारमत्युग्रमसे सा त्रिशूलं पातु नो भीतेर्भद्रकालीनमोऽस्तु ते हिनस्तीदेत्य स्वनेना पूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां न